ओम श्री परमात्मने नमः। अथ गजेन्द्रमोक्षः। नारद उवाच जञ्जप्यान् भगवद्भक्त्या प्रह्लादौ दानवो जपत् गजेन्द्रमोक्षणादिस्तु चतुरस्तान् वदस्व मे। कुलस्य उवाच शृणुष्य कथयिष्यामि जप्यानेतां तपोधन दुःस्वप्ननाशो भवति जययुक्तैः संश्रुतैः स्मृतैः। गजेन्द्रमोक्षणं त्वादौ शृणुष्व तदनन्तरं सारस्वतं ततः पुण्यौ पापप्रशमनौ स्तवौ। सर्वरत्नमयः श्रीमान् त्रिकुटो नाम पर्वतः सूतः पर्वतराजस्य सुमेरोर्भास्करद्युते। क्षीरोदजलवित्याग्रैर्धौतामलो शिलाचलः उत्थितः सागरं विद्वा देवर्षिगणसेवितः। अप्सरोभिः परिवृतः श्रीमान् प्रश्रवणाकुलः गन्धर्वैर्किन्नरैर्यक्षैः सिद्धचारणपन्नगैः विद्याधरैः सपत्निकैः संयतैश्च तपस्विभिः। भृग्द्वीपी गजेन्द्रश्च वृतगात्रो विराजते पुन्नागैः कर्णिकारैश्च बिल्वं ममलकाकपाटलैः च्यूतनीपकदम्बैश्च चन्दनोऽगुरुचम्पकैः शालैस्तालैस्तमालैश्च सरलार्जुनपर्पटैः तच्छन्योर्विविधैर्वक्यैः सर्वतः समलङ्कृतः। नानाधात्वङ्कितैः शृङ्गैरस्रवद्भिः समन्ततः शोभितो रुचिरप्रख्यो श्रीभिर्विस्तीर्णसानुभिः। मृगैः शाखामृगैः सिंहैर्मातङ्गैश्च सदामदैः जीवं जीवकसङ्गुष्टैः चकोरशिखिनार्यतैः। तस्यैकं काञ्चनं शृङ्गं सेवतेजं दिवाकरः नानापुष्पसमाकीर्णं नानागन्धादिवासितं। द्वितीयं राजतं शृङ्गं सेवतेजन्निशाकरः पाण्डुराम्बोदकसङ्काशं तुषारजसन्निभम्। व्रजेन्द्रनीलवैडूर्य तेजोभिर्भासयन् दिशः। तृतीयं ब्रह्मसदनं प्रकृष्टं शुभोत्तमम्। न तत्कृतघ्ना पश्यन्ति न नृशंसा न नास्तिका न तपतस्पशो लोके ये च पापकृतो जनः। तस्य सानुमतः पृष्ठे सरः काञ्चनपङ्कजं कारण्डवसमाकीर्णं राजहंसोपशोभितम्। कुमुदोत्पलकल्हारैः पुण्डरीकैश्च मण्डितं कमलैः शतपत्रैश्च काञ्चनैः समलङ्कृतम्। पत्रैर्वरगतः रक्षैः पुष्पैः काञ्चनसन्निभैः गुल्मैः कीचकवेणूनां समन्तात्परिवेष्टितम्। तस्मिन् सरसि दुष्टात्मा विरूपोऽन्तर्जले स्वयः आसीत् ग्राहो गजेन्द्राणां त्रिपुराकेकरेक्षणः। कदाचित् गजजूथप मदस्रावी जलाकाङ्क्षी पादचारीव पर्वतः वासयन् मदगन्धेन गिरिं मैरावतोपमः। गजो ह्यञ्जनसङ्काशो मदात् तडितलोचनः तृषितः पातुकावोऽसौ अवतीर्णश्च तज्जलं सलिलः पङ्कजवने जूथमध्ये गतश्चरन्। गृहीतस्तेन रौद्रेण ग्राहेणाव्यक्तवृत्तिना पश्यन्तीनां करे शुण्करेणूनां क्रोशन्तीनां च दारुणम्। क्रियते पङ्कजवने ग्राहेणातीवलीयसा वारुणैः संयतः पाशैर्निष्प्रयत्नगतिः कृतः। वेष्ट्यमानः सुघोरैस्तु पाशैर्नागो दृढैस्तथा विस्फुज्य च यथाशक्ति विकृशंश्च महारवान्।
व्यथितः स निरुत्साहो गृहीतो घोरकर्मणा परमापदपापन्नो मनसा चिन्तयत् हरिम्। स तु नागवरः श्रीमान् नारायणपरायण तमेव शरणं देवं गतः सर्वात्मना तदा। एकात्मा निगृहीतात्मा विशुद्धेनन्तरात्मना जन्म जन्मान्तरभ्यासात् भक्तिमान् गरुडध्वजे। नान्यं देवं महादेवा पूजयामास केशवात् वसितामृतफेनाभं शङ्खचक्रगदाधरम्। सहस्रशुभनामानिम् आदिदेवं अजं विभुं प्रगृह्य पुष्कराग्रेण काञ्चनं कमलोत्तमम्। आपत्विमोक्षम् अन्विच्छन् गजस्तोत्रम् उदीरयेत् गजस्तोत्रम् उदीरयेत्। गजेन्द्र उवाच ॐ नमो मूलप्रकृतये अजिताय महात्मने अनाश्रिताय देवाय निःस्पृहाय नमोस्तुते। नमो आद्याय बीजाय आर्षेयाय प्रवर्तिने अनन्तराय चैकाय अव्यक्ताय नमो नमः। नमो गुह्याय गूढाय गुणाय गुणवर्तिने अप्रतर्क्याय प्रमेयाय अतुलाय नमो नमः। नमः शिवाय शान्ताय निश्चिन्ताय यशस्विने सनातनाय पूर्वाय पुराणाय नमो नमः। नमो देवाधिदेवाय स्वभावाय नमो नमः। नमो जगत्प्रतिष्ठाय गोविन्दाय नमो नमः। नमोस्तु पद्मनाभाय नमो जोगद्भवाय च विश्वेश्वराय देवाय शिवाय हरये नमः। नमोस्तु तस्मै देवाय निर्गुणाय गुणात्मने नारायणाय विश्वाय देवानां परमात्मने। नमो नमः कारणवामनाय नारायणाय अमितविक्रमाय श्रीशार्ङ्गचक्रासिगदाधराय नमोस्तु तस्मै पुरुषोत्तमाय। गुह्याय वेदनिलयाय महोदराय सिंहाय दैत्यनिधनाय चतुर्भुजाय ब्रह्मेन्द्र रुद्र मुनिचारुण संस्तुताय देवोत्तमाय वरदाय नमोच्युताय। नागेन्द्र देह शयनासन सुप्रियाय गोक्षीर हेम सुख नीलघनोपमाय पीताम्बराय मधुकैटभनाशनाय विश्वाय चारुमुकुटाय नमो अजराय। नाभि प्रजतकमलश्च चतुर्मुखाय क्षीरोदकर्णवनिकेत यशोधराय नानाविचित्रमुकुटाङ्गदभूषणाय सर्वेश्वराय वरदाय नमो वराय। भक्तिप्रियाय वरदीप्त सुदर्शनाय उल्लारविन्द विपुलाय तलोचनाय देवेन्द्र विघ्नसमोनोद्यत पौरुषाय योगेश्वराय विरजाय नमो वराय। ब्रह्मायनाय त्रिदशनाय लोकाधिपतिनाथाय भावापनाय नारायणायात्महिताय नाय महावराहाय नमस्करोमि। कुटस्थम् अव्यक्तम् अचिन्त्यरूपं नारायणं कारणमादिदेवं जुगान्तशेषं पुरुषं पुराणं तं देवदेवं शरणं प्रपद्ये। योगेश्वरं चारुविचित्रमौळि अज्ञेयमग्रं प्रकृतेः परस्तं क्षेत्रज्ञमात्मं प्रभवं वरेण्यं तं वासुदेवं शरणं प्रपद्ये। अदृश्यम् अव्यक्तम् अचिन्त्यम् अव्ययं महर्षयो ब्रह्ममयं सनातनं वदन्ति यं वै पुरुषं सनातनं तं देवगुह्यं शरणं प्रपद्ये। यदक्षरं ब्रह्म वदन्ति सर्वगं निशम्यजं मृत्युमुखात् प्रमुच्यते तमीश्वरं तृप्तं क्षेत्रज्ञमात्मं प्रभवं वरेण्यं
तं वासुदेवं शरणं प्रपद्ये। अदृश्यम् अव्यक्तम् अचिन्त्यम् अव्ययम् महर्षयो ब्रह्ममयं सनातनं वदन्ति जं वै पुरुषं सनातनं तं देवगुह्यं शरणं प्रपद्ये। यदक्षरं ब्रह्म वदन्ति सर्वगं निशम्यजं मृत्युमुखात् प्रमुच्यते तमीश्वरं तृप्तं मनुत्तमैर्गुणैः परायणं विष्णुमुपैमि शाश्वतम्। कार्यं क्रियाकारणम् अप्रमेयं हिरण्यबाहुं वरपद्मनाभं महाबलं वेदनिधिं सुरेशं व्रजामि विष्णुं शरणं जनार्दनम्। किरीटकेयूरमहार्हनिष्कैर्मण्युत्तमालं कृतसर्वगात्रं पीताम्बरं काञ्चनभक्तिचित्रं मालाधरं केशवमुपयमि। भवोद्भवं वेदविदां वरिष्ठं योगात्मनां साङ्ख्यविदां वरिष्ठम् आदित्यरुद्राश्रि वसुप्रभावं प्रभुं प्रपद्ये अच्युतमात्मवन्तम्। श्रीवत्साङ्कं महादेवं देवगुह्यमनूपमं प्रपद्ये सूक्ष्मम् अचलं वरेण्यम् अभयप्रदम्। प्रभवं सर्वभूतानां निर्गुणं परमेश्वरं प्रपद्ये मुक्तसङ्गानां जतीनां परमां गतिम्। भगवन्तं गुणाध्यक्षम् अक्षरं पुष्करेक्षणं शरण्यं शरणं भक्त्या प्रपद्ये भक्तवत्सलं। त्रिविक्रमं त्रिलोकेशं सर्वेशं प्रपितामहं योगात्मानं महात्मानं प्रपद्येऽहं जनार्दनम्। आदिदेवम् अजं शम्भुं व्यक्ताव्यक्तं सनातनं नारायणम् अणीयांशं प्रपद्ये ब्राह्मणप्रियम्। नमो वराय देवाय नमः सर्वसहाय च प्रपद्ये देवदेवेशम् अणीयां समणोः सदा। एकाय लोकतत्त्वाय परतः परमात्मने नमः सहस्रशिरसे अनन्ताय महात्मने। त्वामेव परमं देवं ऋषयो वेदपारगा कीर्तयन्ति च जं सर्वे ब्रह्मादीनं परायणम्। नमस्ते पुण्डरीकाक्ष भक्तानामभयप्रद सुब्रह्मण्य नमस्तेस्तु त्राहि मां शरणागतिम्। पुलस्त्युवाच भक्तिं तस्यानुसञ्चित्य नागस्यामोघसम्भव प्रीतिमानम् अभवत् विष्णु शङ्खचक्र गदाधर सान्निध्यं कल्पयामास तस्मिन् सरसि केशव गरुडस्थो जगत्स्वामी लोकाधार तपोधन ग्राहग्रस्तं गजेन्द्रं तं च ग्राहं जलाशयात् उज्जहारा प्रमेयात्मा तरसा मधुसूदन स्थलस्थं धारयामास ग्राहं चक्रेण माधव मोक्षयामास नागेन्द्रं पाशद्भ्यः शरणागतम्। स हि देवेण शापेन पूर्गन्धर्वसत्तम ग्राहत्वम् अगमत्कृष्णात् वधं प्राप्य दिवं गतः। गजोऽपि विष्णुना स्पृष्टो जातो दिव्यो वपुः पुमान् आपत् विमुक्तौ जुगपत् गजगन्धर्वसत्तमौ। प्रीतिमान् पुण्डरीकाक्ष शरणागतवत्सल अभवत् त्वत्स देवस स्ताभ्यां चैव प्रपूजितः। इदं च भगवान् योगी गजेन्द्रं शरणागतं प्रोवाच मुनिशार्दूल मधुरं मधुसूदनः। श्रीभगवानुवाच जे मां त्वां च सरश्चैव ग्राहस्य च विदारणं गुल्मकी च परेणूनां रूपं मेरोः श्रुतस्य च अश्वत्थं भास्करं गङ्गां नैमिषारण्यमेव च संस्मरिष्यन्ति मनुजाः प्रयताः
स्थिरबुद्धय कीर्तयिष्यन्ति भक्त्या च श्रुष्यन्ति च शुचिव्रता दुःस्वप्नो नश्यते तेषां सुस्वप्नश्च भविष्यति मात्स्यं कूर्मं च वाराहं वामनं तीर्थमयव च नारसिंहं च नागेन्द्रं सृष्टिप्रलयकारकम् एतानि प्रातरुत्थाय संस्मरिष्यन्ति ये नरा सर्वपापैः प्रमुच्यन्ते पुण्यं लोकमवाप्नुयुः। पुलस्त्य उवाच एवम् उक्त्वा ऋषिकेशो गजेन्द्रं गरुडध्वज स्पर्शयामास हस्तेन गजं गन्धर्वमेव च ततो दिव्यवपुर्भूत्वा गजेन्द्रो मधुसूदनं जगाम शरणं विप्र नारायणपरायण ततो नारायण श्रीमान् मोक्षयित्वा गजोत्तमं पापबन्धा च शापाच्च ग्राहं च अद्भुतकर्मकृत् ऋषिभिः स्तूयमानश्च देवगुह्यपरायणे गतः स भगवान् विष्णुर्दुर्विज्ञयेह गति प्रभु गजेन्द्रमोक्षणं दृष्ट्वा देवाः शक्रपुरोगमा भवन्तीरे महात्मानं प्रभुं नारायणं हरिं महर्षयचारणाश्च दृष्ट्वा गजविमोक्षणं विस्मयोत्फुल्लनयना संस्तुवन्ति जनार्दनं प्रजापतिपतिर्ब्रह्मा चक्रपाणिविचस्थितं गजेन्द्रमोक्षणं दृष्ट्वा इदं वचनम् अब्रवीत् ज इदं शृणुयात् नित्यं प्रातरुत्थाय मानवः प्राप्नुयात् परमां सिद्धिं दुःस्वप्नः तस्य नश्यति गजेन्द्रमोक्षणं पुण्यं सर्वपापप्रणाशनं कथितेन श्रुतेन च तपोधन गजेन्द्रमोक्षणेनेह सद्यः पापात् प्रमुच्यते एतत् पवित्रं परमं सुपुण्यं संकीर्तनीयं चरितं मुरारे यस्मिन् कीलोक्ते बहुपापबन्धना लभ्यते मोक्षदुरधेन यद्वत् अजं वरेण्यं वरपद्मनाभं नारायणं ब्रह्मनिधिं सुरेशं तं देवगुह्यं पुरुषं पुराणं वन्दाम्यहं लोकपतिं वरेण्यं। पुलस्त्य उवाच एतत्तवोक्तं प्रवरं स्तवानां स्तवं मुरारेर्वरनागकीर्तनं यः कीर्त्य संसृत्य तथा विचिन्त्य पापापनोदं पुरुषो लभेत। इति श्री वामनपुराणे वामनप्रादुर्भावे गजेन्द्रमोक्ष समाप्तः।